नमस्कार। प्रस्तुत है श्री प्रयागराज स्तोत्र, जिसमें तीर्थराज प्रयाग जी की स्तुति वर्णित है, जो श्री मत्स्य पुराण में प्रयागराज महात्म्य के नाम से भी जाना जाता है। श्री गणेशाय नमः। सुरमुनिदितिजेन्द्रैः सेव्यतेजोस्ततन्द्रैर्गुरुतरदुरितानां का कथा मानवानां। स भुवि सुकृतकरतुर्वाञ्छितावाप्तिहेतुर्जयति विजितजागस्तीर्थराजः प्रयागः। श्रुतिः प्रमाणं स्मृतयः प्रमाणं पुराणमप्यत्र परं प्रमाणम्। यत्रास्ति गंगा यमुना प्रमाणं स तीर्थराजो जयति प्रयागः। न यत्र योगाचरणप्रतीक्षा न यत्र यज्ञेष्टिविशिष्टदीक्षा न तारकज्ञानगुरोरपेक्षा स तीर्थराजो जयति प्रयागः। चिरन्निवासन्न समीक्षते यो ह्युदारचित्तः प्रददाति चक्रमात्। यः कल्पितार्थांश्च ददाति पुंसः स तीर्थराजो जयति प्रयागः। यत्राप्लुतानां न यमो नियन्ता यत्रास्थितानां सुगतिप्रदाता यत्राश्रितानाममृतप्रदाता स तीर्थराजो जयति प्रयागः। पुर्यः सप्तप्रसिद्धाः प्रतिवचनकरीस्तीर्थराजस्य नार्यः। नैकट्यान्मुक्तिदाने प्रभवति सुगुणा काश्यते ब्रह्म यस्यां। सेयं राज्ञी प्रधाना प्रियवचनकरी मुक्तिदानेन युक्ता। येन ब्रह्माण्डमध्ये स जयति सुतरान् तीर्थराजः प्रयागः। तीर्थावली यस्य तु कण्ठभागे दानावली वल्गतिपादमूले व्रतावली दक्षिणपादमूले स तीर्थराजो जयति प्रयागः। आज्ञापि यज्ञाः प्रभवोऽपि यज्ञाः सप्तर्षिसिद्धाः सुकृतानभिज्ञाः। विज्ञापयन्तः सततं हि काले स तीर्थराजो जयति प्रयागः। सितासिते यत्र तरङ्गचामरे नद्यौ विभाते मुनिभानुकन्यके। लीलातपत्रं वट एकसाक्षात् स तीर्थराजो जयति प्रयागः। तीर्थराजप्रयागस्य माहात्म्यं कथयिष्यति। शृणुयात् सततं भक्त्या वाञ्छितं फलमाप्नुयात्। श्रीमत्स्यपुराणे प्रयागराजमाहात्म्याष्टकं समाप्तम्। श्रीकृष्णार्पणमस्तु।